भाव्यामुत ते नमः जाते रुद्रशिवातनूरघोरा पापकाशिनी तयानस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः जामिखं गिरिशन्तहस्ते बिभर्त्यस्तवे शिवं गिरित्रतां कुरु माहि कुंसीः पुरुखं जगतः शिवेन वचसा त्वा गिरिशाख्या वदामसि यथा नः सर्वं जगदयक्ष्मग्गो सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिखक अहि च सर्वान् जम्बये च सर्वान् च जातु धान्यो धरातिः पराशुव असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः चेचैनको रुद्रा अभितो ऋक्षुश्रिताः सहस्ररूपैखा